लेसन् 15 एकलव्यस्य गुरुभक्तिः। पुरा हस्तिनापुरराज्ये एकः धनुर्विद्यायाः आचार्यः आसीत्। तस्य नाम आसीत् द्रोणाचार्यः इति। सः धनुर्विद्यायाः श्रेष्ठः आचार्यः आसीत्। सः कौरवपाण्डवानां गुरुः आसीत्। द्रोणाचार्यस्य प्रशंसामाकर्ण्य एकः भिल्लबालः तस्य समीपम् आगच्छत्, गुरो प्रणमामि अहं भिल्लबालः एकलव्यः नाम। अहं भवतः शिष्यं भवितुमिच्छामि। कृपया शस्त्रविद्यायां स्वशिष्यं स्वीकृत्य मह्यमपि शस्त्रविद्यां यच्छतु। गुरुः अवदत्, एकलव्य, अहं राजगुरुः अस्मि, अतः अहं तुभ्यं विद्यां दातुं समर्थः न अस्मि। अहं केवलं राजकुमारेभ्यः एव विद्यां यच्छामि। पुनः एकलव्यः अकथयत्, भवानेव मम गुरुः, अतः भवतः आशीर्वादाय प्रार्थये। अधुना आचार्यः सक्रोधम् एकलव्यम् अवदत्, अहं कौरवान् पाण्डवान् च धनुर्विद्यां शिक्षयामि, मम पार्श्वे समयः नास्ति। निराशः भूत्वा एकलव्यः गृहम् आगच्छत्। किन्तु गुरुं द्रोणाचार्यं प्रति तस्य भक्तिः न्यूना न अभवत्। सः आचार्यस्य मूर्तिम् अरचयत्। प्रतिदिनं प्रातः मूर्तिं नत्वा सः धनुर्विद्यायाः अभ्यासम् अकरोत्। शीघ्रमेव सः निपुणः धनुर्धरः अभवत्। सर्वत्र तस्य ख्यातिः प्रासरत्। एकदा पाण्डवानां कुक्कुरः वने तं प्रति अभषत्। एकलव्यः बाणैः तस्य मुखम् अपूरयत्। कुक्कुरं दृष्ट्वा क्रुद्धाः पाण्डवाः गुरोः समीपम् अगच्छन् कुक्कुरं च तम् अदर्शयन्। आचार्यः तस्य धनुर्विद्यायाः अभ्यासेन आश्चर्यचकितः अभवत्। द्रोणाचार्यः वनम् आगच्छत्। एकलव्यं च अपृच्छत्, कः तव गुरुः? एकलव्यः प्रत्यवदत्, भवानेव मम गुरुः। सः गुरुं तस्य मूर्तिमपि अदर्शयत्। द्रोणाचार्यः तदा अवदत्, यदि अहं तव गुरुः तदा गुरुदक्षिणायां स्व अङ्गुष्ठं मह्यं यच्छ। ततः एकलव्यः दक्षिणारूपेण स्वहस्तस्य अङ्गुष्ठम् आचार्याय अयच्छत्। सः गुरुभक्तः आसीत्। आचार्यः तस्य भक्तिभावनया आश्चर्यचकितः अभवत्।